श्री गुरुभ्यो नमः। अद्यतनीय कक्षां प्रति स्वागतम्। वयम् आरभामहे। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। तत्कर्म यन्न बन्धाय साविद्याया विमुक्तये आयासाय परं कर्म विद्यान्यशिल्पनैपुण्यम्। मातृश्री अनुवर्ते। श्री गुरुभ्यो नमः। सर्वेभ्यः कक्ष्यां प्रति स्वागतं। श्रूयते खलु? अस्तु। मङ्गलं कृतं वा? हरि ओम्। कृतं मङ्गलं कृतम्। अस्तु। इदानीं किं पूर्वम् अस्माभिः दृष्टम् इत्युक्तौ तत्र वर्णानाम् उपदेशः कुतः कर्तव्यः इति विचारः आरब्धः। तत्र वृत्तिसमवायार्थः वर्णानाम् उपदेशः कर्तव्यः, अनुबन्धकरणार्थश्च वर्णानाम् उपदेशः कर्तव्यः, अपि च इष्टबुद्ध्यर्थश्च वर्णानाम् उपदेशः कर्तव्यः इति अस्माभिः सिद्धान्तितं। तर्हि इष्टबुद्ध्यर्थः वर्णानाम् उपदेशः क्रियते चेत् इदानीं ये उदात्त अनुदात्त स्वरित अनुनासिक अननुनासिक ह्रस्वदीर्घप्लुत इत्यादि भेदयुक्ताः अपि वर्णाः अस्माभिः इष्टाः, तेषां वर्णानाम् उपदेशः न कृतः इति कृत्वा तेषां ग्रहणं न स्यात् खलु इत्याक्षेपः कृतः। तत्प्रति आकृत्युपदेशात् सिद्धम् इति उत्तरं दत्तम्। इत्युक्तौ आकृतिः इत्युक्तौ जातिः इत्यर्थः। जातिपक्षः यद्याश्रीयते तर्हि अत्वजातियुक्ताः एवं इत्वजातियुक्ताः उत्वजातियुक्ताः इति तत्तज्जातीयकाः सर्वेपि वर्णाः गृह्यन्ते इति कृत्वा पुनः तत्र ये वर्णाः इष्टाः तेषां सर्वेषामपि वर्णानाम् उपदेशः सिद्ध्यति इत्युक्तम्। तदुपरि आक्षेपः कृतः, यदि आकृत्युपदेशात् सिद्धम् इत्युच्यते तर्हि कलादिदोषसहितेष्वपि वर्णेषु अत्वादिजातयः वर्तन्ते इति कृत्वा तद्दोषसहितानां वर्णानाम् अपि ग्रहणं सम्भवति खलु। ते तु न इष्टाः, अनिष्टाः ये कलादिदोषयुक्ताः वर्णाः तेषामपि उपदेशः सिद्धः भवति खलु इत्याक्षेपः कृतः। तत्र कलादिदोषाः के इति अस्माभिः पूर्वत्रकक्ष्यायां दृष्टं खलु। स्मृतं वा एतावत्? हरि ओम्। हरि ओम्। श्रूयते? श्रूयते। स्मृतं खलु एतावत् पूर्वम् अस्माभिः पठितम्? इदानीम् इतः परं भाष्यकारैः यः दोषः भवद्भिः उक्तः सः दोषः न इत्युच्यते। इत्युक्तौ आकृत्युपदेशात् कलादिदोषसहितानामपि वर्णानां ग्रहणं भवति इति यः दोषः प्रदर्शितः सः दोषः न। कुतः दोषः न इति चेत् गर्गादिपाठसामर्थ्यात् कलादिदोष इत्युक्तौ संवृतादयः ये दोषाः प्रदर्शिताः तेषां निवृत्तिः भवति। इत्युक्तौ गर्गादिः गणः, गणे शब्दानां ये अभीप्सिताः शब्दाः तेषां पाठः कृतः। तत्रापि ये वर्णाः इष्टाः तेषामेव पाठः कृतः इति कृत्वा
इत्युक्तौ ये समीचीनाः शुद्धाः वर्णाः तेषामेव उपदेशः कृतः इत्यस्मात् गर्गादिपाठसामर्थ्यात् कलादिदोषरहितानां रहिते एव वर्णे अत्वादयः जातयः गत्वा तिष्ठन्ति इति कृत्वा, इत्युक्तौ ते एव समीचीनाः वर्णाः इति कृत्वा गर्गादिपाठसामर्थ्यात् कलादिदोषसहितानां वर्णानां निवृत्तिर्भवति इति कृत्वा यः दोषः भवद्भिः प्रदर्शितः सः दोषः न इत्युच्यते। अवगतं वा? गर्गादिपाठसामर्थ्यात् कलादिदोषसहितानां वर्णानां निवृत्तिर्भवति इति कृत्वा आकृत्योपदेशात् वर्णा समीचीनानाम् इत्युक्तौ सहितानां वर्णानां निवृत्तिर्भवति इति समीचीनम् इत्युक्तम्। अवगतं वा? तत्र गर्गादिपाठ नाम किम्? गर्गादिः इति गणपाठः सः। तत्र गणे शब्दाः पठिताः, तत्र ये शब्दाः पठिताः तत्र वर्णाः अपि सन्ति इति कृत्वा कलादिदोषरहिताः एव वर्णाः तत्र उपदिष्टाः। तस्मात् समीचीनानां वर्णानां प्रतिपत्तिः गर्गादिपाठसामर्थ्यात् भवति इत्युच्यते। अवगतं वा? वदन्तु महोदय। गर्गादिपाठे गर्गादिपाठः नाम गणपाठः। तत्र पठितत्वात् तत्र ये दोषाः अमृतादयः ये दोषाः न सन्ति। एवं सत्यं। परन्तु यत्र दोषाः भवन्ति तत् कथम्? इत्युक्तौ दोषसहितानां पाठः तत्र न कृतः खलु, अतः ते दोषाः निवृत्ताः भवन्ति इति। वा इदानीं गर्गादिगणे गर्ग इति शब्दः पठितः। अस्तु, तत्र गकारोत्तरवर्ति अकारः पठितः। यः अकारः पठितः सः अकारः संवृतादिदोषरहितः पठितः। अस्तु, अतः योऽयम् अकारः सः कलादिदोषरहितः इति ग्रहणं गर्गादिपाठसामर्थ्यात् भवति इति। अवगतं वा? अत्र अकारस्य उच्चारणं ककारेण सह कृतमिति कृत्वा तत्र दोषरहितः। एवं सत्यं, सः एव अकारः खलु सर्वत्र अस्माभिः प्रयुज्यते। तर्हि स्वराणाम् उच्चारणं यदि स्वाधीनतया कुर्मः, अत्र ककारेण सह उच्चारितं नाम किञ्चन व्यञ्जनेन सह उच्चारितं स्वाधीनतया यदा उच्चारणं तत्र दोषाः भवितुम् अर्हन्ति। न न न न गकारेण सह यदि अकारः पठितः तर्हि स्वतन्त्रः एव खलु सः अकारः। यद्यपि गकारेण सह पठितः तथापि सः स्वतन्त्रः एव खलु। स्वातन्त्र्येण यथा अ इति वयं पठामः तद्वत् स्वतन्त्रः अकारः एव अत्र गकारेण सह पठ्यमानः तावदेव, तत्र भेदः नास्ति। इत्युक्तौ भवताम् इदानीं प्रश्नः भवताम् आशयः एवं वा? गकारेण सह अत्र अकारः पठितः इति कृत्वा दोषयुक्तः अकारः अयं न, यदि स्वातन्त्र्येण अकारं पठामः तदा कलादिदोषसहितः अकारः स्यात् इति खलु भवतां प्रश्नः? तदेव प्रश्नः। गकारेण सह उच्चार्यमाण दोषरहितः तर्हि एवं स्वतन्त्रतया नाम किं सामान्यः स्वरः यत्र उच्चार्यते
तत्र दोषः भवितुम् अर्हति, अत्र दोषः भवितुं न अर्हति वा? चकारेण सह इदानीं अपि प्रश्न स्वतन्त्रेण उच्चार्यते। एवं सम्यक् सम्यक् भवताम् आशयः समीचीनः, परन्तु प्रश्नः कः वर्तते इत्युक्तौ कलादिदोषाः वर्तन्ते खलु, कलादिदोषाः वर्तन्ते इति कृत्वा आकृत्युपदेशः इति यदि उच्यते तर्हि सहितेषु अपि वर्णेषु अत्वजातिः वर्तते खलु। अत्वम् इति जातिः यत्र दोषरहिताः वर्णाः अस्माभिः पठ्यन्ते तत्रापि वर्तते इति कृत्वा आकृत्युपदेशात् तेषामपि सङ्ग्रहः स्यात् इति आक्षेपः कृतः। तत्प्रति किम् उत्तरम् इत्युक्तौ तत्र गर्गादिः यः गणः वर्तते तत्र गणे पाणिनिना अस्माभिः दोषः कर्तुं शक्यते, सत्यं भवद्भिः यथा उक्तं तथा अस्माभिः सामान्यैः मानवैः स्वतन्त्रेण यत्र अकारः पठ्यते तत्र दोषयुक्तः अकारः पठितुं शक्यते, परन्तु आचार्यः पाणिनिः खलु गर्गादिगणं पठितवान्, सः तु दोषरहितमेव वर्णान् पठति। गर्गादिगणे प्रयोगकाले प्रयोगः सः तस्य, अतः तत्र सः दोषरहितान् वर्णान् एव पठितवान् इति कृत्वा ते एव वर्णाः समीचीनाः कलादिदोषरहिताः इति ग्रहणम् अस्माकं भवति इति कृत्वा आकृत्युपदेशः क्रियते चेत् कलादिदोषसहितानां सङ्ग्रहः न भवति, यथा रहितानाम् एव पाठं सः तत्र कृतवान् इति कृत्वा इति उत्तरं समाधानम्। अवगतं वा महोदय? अस्माभिः दोषः कर्तुं शक्यते, अस्माकं पाठे दोषः स्यात्, परन्तु आचार्यस्य पठने दोषः तु नास्ति इति। सत्यम्, गतं वा? आचार्यस्य पठने दोषः नास्ति। एवं यः दोषः भवितुम् अर्हति तेषां निराकरणम् अथवा समाधानं कथं कर्तुं शक्नोमि? अस्माभिः यत्र पठ्यते तत्र वा? आमां सत्यम्। इदानीम् अस्माभिः यत्र यः पठ्यते गर्गादिगणे, अस्माभिः यदि गर्गादिगणस्य उच्चारणं क्रियते तत्र अवश्यं दोषः भवितुम् अर्हति, तत्र परिहारः नास्ति, परन्तु आचार्यस्य विषये खलु, आचार्यः तु दुष्टं न पठति, अतः आचार्यस्य यत् पठनं तत्र तु दोषरहिताः वर्णाः एव सन्ति, अतः गर्गादिगणपाठात् कलादिदोष सहितानां वर्णानां निवृत्तिर्भवति, निवृत्तिः अस्ति इति आचार्यस्य पाठात् ज्ञायते इति। अस्माकम् अवश्यम् अस्माकं पाठे तु दोषाः भवन्ति एव। अवगतं वा महोदय? स्पष्टं वा? आम् स्पष्टम्। अस्तु, तर्हि इदानीं तदुपरि पुनरप्याक्षेपः क्रियते, यदि किञ्चित् अस्माभिः सामर्थ्यं कल्प्यते तादृशस्य सामर्थ्यस्य प्रयोजनान्तरं न स्यात् खलु। प्रकृते गर्गादिगणपाठस्य प्रयोजनान्तरं वर्तते, यदि प्रयोजनान्तरं वर्तते तर्हि गर्गादिगणपाठसामर्थ्यात् कलादिदोषाणां निवृत्तिः, संवृतादिदोषाणां निवृत्तिः इति कथं वक्तुं शक्यते इति प्रश्नः। यतः गर्गादिगणपाठस्य प्रयोजनान्तरं वर्तते। किं तत् प्रयोजनम् इति चेत् गर्ग इति शब्दः एव प्रयोक्तव्यः, न गार्ग्यः इति, न गार्ग्यशब्दः न पठनीयः, गर्गशब्दः एव पठनीयः इत्येतत् गर्गादिगणपाठस्य प्रयोजनम्। अतः गर्गादिगणपाठस्य इदं प्रयोजनं वर्तते इति कृत्वा कलादिदोषराहित्यं गर्गादिगणपाठस्य प्रयोजनं भवितुं नार्हति खलु इति इदानीं प्रश्नः। अवगतं वा? हरि ओम्। श्रूयते भगिनि, श्रूयते। अवगतं वा? आमाम्।
गर्गा इदानीं मूलं पठामि। गर्गादि विदादि पाठसामर्थ्यात् संवृतादीनां निवृत्तिर्भविष्यति इत्युक्तम्। तदुपरि पुनराक्षेपः अस्त्यन्यत् गर्गादि विदादि पाठे प्रयोजनं किम् इति चेत् समुदायानां साधुत्वं यथा स्यात् इत्येतदर्थं गर्ग इति समुदाय शब्दसमुदायस्य साधुत्वं यथा स्यात् इत्येतदर्थं गर्गादि गणे शब्दानां पाठः कृतः, तेन कलादिदोषाणां निवृत्तिर्न भविष्यति इत्युक्तम्। तत्र प्रदीपः गर्ग इत्यादिना एव सन्निवेशेन गर्गादीनां साधुत्वं यथा स्यात् गार्ग्य इत्यादीनां मा भूत्। ततश्च तद्गतानाम् एव अकारादीनां दोषनिवृत्तिः स्यात् न तु समुदायान्तरस्थानम्। यद्यपि प्रत्ययविध्यर्थः गर्गादीनां पाठः तथापि प्रसंगात् समुदायसाधुत्वाय अपि भवति इति। इदानीं गर्गादिगणे पाठः कुतः गर्गादिशब्दानां पाठः तत्र गर्गादिगणे कुतः कृतः इत्युक्तौ गर्गादिभ्यो यन् प्रत्ययविधानार्थं गर्गादिगणे शब्दानां पाठः कृतः, परन्तु तस्मात् प्रयोजनान्तरमपि किं सिद्ध्यति इत्युक्तौ गर्ग इति समुदायस्य साधुत्वं सिद्ध्यति इत्युच्यमानम्। प्रदीपः अवगतः इति मन्ये, अग्रे गच्छामि। तर्हि इदानीं गर्गादिगणे शब्दानां पाठात् कलादिदोषाः ये वर्तन्ते तेषां निवृत्तिर्न भवति इति सिद्धं। तर्हि किं कर्तव्यम् इति चेत् तत्र एकदेशी मतम् उच्यते। एवं तर्हि 18 भेदयुक्तानामपि वर्णानां पृथक् पाठः कर्तव्यः स्यात्। एवं पृथक् समीचीनतया पाठः क्रियते चेदेव कलादिदोषसहिताः वर्णाः निवृत्ताः भवन्ति इति एकदेशी मतम्। तदेव एकदेशी वदति। एवं तर्हि 18 भिन्नां निवृत्तकलादिकाम् अवर्णस्य प्रत्यापत्तिं वक्ष्यामि इति। इत्युक्तौ कलादिदोषरहिताम् अवर्णां वक्ष्यामि इति वदति एकदेशी। निवृत्तकलादिकमिति अकारस्य संवृतत्वात्। अत्र निवृत्तकलादिकम् इति कुतः पठितम् इति चेत् संवृतादिकम् इति वक्तव्ये निवृत्तकलादिकम् इति कुतः पठितम् इति चेत् संवृत इति अकारस्य भेदः वर्तते इति कृत्वा भ्रमः स्यादित्येतदर्थं निवृत्तकलादिकम् संवृतादिकम् इति नोक्तम्, अपि तु निवृत्तकलादिकम् इत्युक्तम्। अकारस्य निदर्शनार्थत्वात् सवर्णानां शास्त्रान्ते प्रत्यापत्तिः इत्यर्थः। इत्युक्तौ अत्र अवर्णः तावत् अवर्णः उच्यते चेत् अन्येषामपि संग्रहः भवति। अन्येषामपि वर्णानां विषये एवमेव पृथक् तेषामपि प्रत्यापत्त्यर्थम् इत्युक्तौ ज्ञानार्थं सर्वेषाम् अपि वर्णानां पृथक् पाठः कर्तव्यः इत्यर्थः। इत्युक्तौ 18 भेदयुक्ताः सर्वेपि वर्णाः पठनीयाः इत्युक्तम्। तर्हि वक्तव्या। किं तर्हि सा प्रतिपत्तिः वक्तव्या वा इति चेत् लिङ्गार्थात् प्रत्यापत्तिः इति। लिङ्गं नाम चिह्नम् इत्यर्थः। तत्र लिङ्गं नाम चिह्नम् इत्यर्थः। अर्थशब्दस्य निवृत्तिः इत्यर्थः। कलादिदोष निवृत्त्यर्थं सा प्रतिपत्तिः वक्तव्या इत्युक्तौ प्रत्येकं वर्णस्य भेदयुक्तपाठः कर्तव्यः इत्युच्यते। तर्हि तादृशपाठः वक्तव्यः। यद्येवं पृथक् एकैकस्यापि वर्णस्य तद्गतभेदसहिताः वर्णाः उपदिश्यन्ते चेत् यदस्माभिः उच्यते इत्संज्ञा वा अनुबन्धादिकं वा
तन्न वक्तव्यं भवति। यतः सर्वेपि वर्णाः अस्माभिः मुखतः उच्यमानाः इति कृत्वा अनुबन्धादिकं पुनः वक्तव्यमिति न भवति। तर्हि कथं सिद्ध्यति, अनुबन्धादिकं कथं सिद्ध्यति इति चेत् आदिः कलैः सह इत्यादि आदिः कलैः सह। कलः इत्युक्तौ वर्णः इत्यर्थः प्रकृते। एवम् उच्यते चेदेव स्थानुबन्धकाः इत्युक्तौ अण् इत्यादि प्रत्याहाराः सिद्ध्यन्ति इति कृत्वा यद्येवं सर्वेषां वर्णानां पाठः अस्माभिः क्रियते तर्हि लोपादिकं वा अथवा अनुबन्धादिकं वा न वक्तव्यं भवति इत्युच्यते। तदेव उक्तं यद्यप्युच्यते यद्येवं पृथक् सर्वेषां वर्णानां प्रतिपत्तिः उच्यते अथवा तर्हि यद्येवम् उच्यते तर्हि अनेकम् अनुबन्धशतं नोच्चार्यं। यदस्माभिः अनुबन्धादिकम् उच्चारितम् उन् ऋ लिक् इत्यादि तद् वक्तव्यमिति नास्ति। इत्संज्ञा च न वक्तव्या, तेषाम् अनुबन्धानाम् इत्संज्ञा अपि वक्तव्या इति नास्ति। लोपश्च न वक्तव्यः। यदनुबन्धैः अस्माभिः क्रियते तत् कलादिभिरेव सिद्ध्यति इति कृत्वा पुनः अनुबन्धादिकं न वक्तव्यं भवति एतत् पक्षे इत्युच्यते। तर्हि अयं पक्षः समीचीनः वा इति चेत् एवं भवितुम् अर्हति। इदानीम् अनुबन्धादिकम् अनुक्त्वा केवलं वर्णान् उच्चार्य यदनुबन्धैः अस्माभिः साध्यते तत् कलाब्दिभिरेव साधयितुं शक्यते, परन्तु तत् किं न भवति इत्युक्तौ पाणिनीयं न भवति इत्युच्यते। तदेव उक्तं सिद्ध्यत्येवम्, एवं भवितुमर्हति, परन्तु अपाणिनीयं तु तद्भवति। अपाणिनीयं तु भवति। तत् किं भवति इत्युक्तौ अपाणिनीयं भवति, पाणिनीयं तु न भवति। तस्मात् यथा न्यासमेव अस्तु। एवं यथा अस्माभिः यथा पाणिनिना न्यासः कृतः तथैव भवतु इत्युच्यते। अवगतं वा? हरि ओम्। प्रश्नः सन्ति वा? एकवारं पठनीयं महोदय। किम्? पुनरेकवारं वदन्तु। पुनः किं किञ्चित् कुत्र क्लेशः वक्तव्यम्? अस्ति अवगमने। एवं वा? कुत्र, कस्मिन्, कुतः नावगतम्? गार्गेय इत्यादि पठितवती खलु? ततः एव नावगतम्। Actually, I missed अस्तु, पुनः classes. अस्तु, इदानीम् आकृत्युपदेशात् यदि सर्वेषां वर्णानां ग्रहणं भवति इत्युच्यते। इदानीं पश्यन्तु, वर्णानाम् उपदेशः कर्तव्यः, वृत्तिसमवायार्थः वर्णानाम् उपदेशः कर्तव्यः इत्युक्तं पूर्वम्। इत्युक्तौ अ इ उ ऋ लृ इत्यादीनां वर्णानाम् उपदेशः वृत्तिसमवायार्थः कर्तव्यः इत्युक्तम्। अपि च इष्टान् वर्णान् भोत्स्यामहे। इष्टाः अभीप्सिताः ये वर्णाः अथवा ये शब्दाः ते एव वर्णाः प्रयोक्तव्याः वक्तव्याः इत्येतदर्थं वर्णानाम् उपदेशः कर्तव्यः इत्युक्तम्। इदानीं तत्र अ इ उन् इति वर्णसमुदायः इत्युक्तौ माहेश्वरसूत्रेषु तावत् दीर्घभेदयुक्ताः वर्णाः वा ह्रस्वभेदयुक्ताः वर्णाः वा अथवा उदात्त अनुदात्तादि भेदयुक्ताः ये वर्णाः ते न उपदिष्टाः खलु। ते न उपदिष्टाः इति कृत्वा ते अपि इष्टाः। इष्टान् वर्णान् भोत्स्यामहे इत्येतदर्थं वर्णानाम् उपदेशः कृतः इति कृत्वा ते अपि इष्टाः, परन्तु तेषां सङ्ग्रहः उपदेशान् न जायमानः खलु इति आक्षेपः कृतः। तदर्थं किम् उत्तरं दत्तम् इत्युक्तौ आकृत्युपदेशात् सिद्धम् इत्युत्तरं दत्तम्। इत्युक्तौ जातिपक्षः अस्माभिः अत्र गृह्यते इति कृत्वा अत्वम् इति जातिना एवम् उत्वम् इति जातिना एवं सर्वेषां वर्णानां तत्तज्जातिना
तत्तद्भेदयुक्ताः सर्वेऽपि वर्णाः गृह्यन्ते, दोषः अत्र न भवति, आकृत्युपदेशादेव सिद्ध्यति। एवम् उदात्तानुदात्तादि भेदयुक्ताः अपि वर्णाः गृह्यन्ते इति कृत्वा न दोषः इति उत्तरं दत्तम्। तदुपरि आक्षेपः कृतः, इदानीं यदि एवम् आकृत्युपदेशात् सिद्धमित्युच्यते तर्हि तत्र संवृतादयः दोषाः वर्तन्ते, संवृतकलादयः दोषाः वर्तन्ते अकारादिषु वर्णेषु इति कृत्वा संवृतकलादयः दोषाः के इति ह्यः पाठे उक्तं भगिनी, तदेकवारं शृणोति चेत् भवत्यै अवगम्यते। इदानीम् अवगम्यमानं वा? आं महोदय, धन्यवादः। अस्तु, इदानीं तत्तद्दोषसहिताः अपि वर्णाः आकृत्या गृहीताः भवन्ति इति कृत्वा दोषः खलु, तेषां निवृत्तिः कथम् इति प्रश्नः पृष्टः। अतः उक्तम् आकृत्युपदेशात् तत्तद्दोषसहिताः वर्णाः गृह्यन्ते इति नास्ति, अयं दोषः न। कुतः इति चेत् गर्गादिगणे पाणिनिना समीचीन दोषरहिताः एव वर्णाः तत्र पठिताः, प्रयोगकाले तेन पठिताः इति कृत्वा दोषरहितानां इत्युक्तौ अकारः इत्युक्तौ दोषरहितः एव तेन पठितः इति कृत्वा, इकारः इत्युक्तौ दोषरहितः एव तेन गर्गादिगणे पठितः इति कृत्वा गर्गादिगणपाठसामर्थ्यात् कलादिदोषसहितानां वर्णानां निवृत्तिर्भवति इत्युक्तम्। तदुपरि पुनराक्षेपः कृतः, गर्गादिगणपाठस्य प्रयोजनान्तरं वर्तते। किं प्रयोजनम् इति चेत् गर्ग इति समुदायः एव विवक्षितः, न गार्ग्य इति समुदायः इति। समुदायान्तरस्य निवृत्त्यर्थं गर्गादिगणे पाठः कृतः शब्दानां, तस्मात् गर्गादिगणपाठसामर्थ्यात् कलादिदोषसहितानां वर्णानां निवृत्तिर्न भवति खलु इत्याक्षेपः कृतः। अतः तत्र एकदेशीमतम् इदानीम् आरब्धं। तर्हि गर्गादिदोषसहितानां वर्णानां निवृत्त्यर्थं किं वक्तव्यं? पुनः कलादिदोषरहिताः 18 भेदयुक्ताः सर्वेपि वर्णाः प्रतिपत्तव्याः इत्युक्तौ पठनीयाः इति उक्तम्। अतः तर्हि पठनीयं, तर्हि वक्तव्यम् इत्युक्तम्। यद्येवं दोषसहिताः सर्वेपि वर्णाः इत्युक्तौ तत्तद्भेदयुक्ताः सर्वेपि वर्णाः उच्चार्यन्ते इति चेत् इत्संज्ञा वा लोपश्च लोपः वा अनुबन्धादिकं वा यत् पाणिनिना कृतं तत्सर्वं न कर्तव्यं भवति। तत् यतः एवं कलादिदोषसहिताः यदि वर्णाः वर्तन्ते तर्हि कलादिदोषसहितैरेव वर्णैः वर्णानां निवृत्तिः प्रतिवर्णपाठेन क्रियते चेत् तेनैव अनुबन्धादिकं सिद्ध्यति इति कृत्वा पुनः पाणिनिना यः प्रयासः कृतः सः न कृतः भवति इत्युक्तम्। तत्प्रति किम् उक्तं भाष्यकारैः इति चेत् अस्तु, एवं कलादिदोषरहितपाठैः पाणिनिना यदुच्यमानं तत् सिद्ध्यति, परन्तु तत् पाणिनीयं न भवति, तद् अपाणिनीयं भवति इत्युक्तम्। अवगतं वा भगिनी? एतावत्पर्यन्तं पठितम् अस्माभिः। आं भगिनि, धन्यवादः। अवगतम्। अस्तु, सर्वैरपि अवगतं वा? इदानीं वयं वर्णोपदेशप्रयोजनं विषये सम्यक्, वर्णोपदेशस्य किं प्रयोजनं वर्णानाम् उपदेशस्य इति अस्माभिः दृश्यमानम्। अवगतं वा? आम् महोदय। अस्तु, तर्हि महोदय, गतवर्गे यत् अंशं वयम् अधीतवन्तः तत्र किं ये दोषाः वर्णिताः परिगणिताः, ये पुनः संवृतादयः, तत्र केचन दोषाः परिगणिताः, पुनः अपराः तत्र अपि केचन दोषाः परिगणिताः। तत्र केचन दोषाः
द्विवारं परिगणितः इति दृश्यते। तयोः मध्ये भेदः अस्ति वा कुत्र कुत्र महोदय? यथा अत्र किम् अस्ति, ग्रस्तं ग्रस्तः ग्रस्तः ग्रस्तं, निरस्तः निरस्तं, पुनः नास्ति स्मातः खलु स्मातं, एणीकृतः एणीकृतं। कुत्र? ओके ओके, पक्षान्तरे भेदः वर्तते इति वा? सम्यक्। इदानीं तत्र कः आशयः इत्युक्तौ, केचन किं वदन्ति इत्युक्तौ संवृतः कलः ध्मातः इत्यादयः दोषाः इति वदन्ति केचन। अन्ये केचन किं वदन्ति इत्युक्तौ तेषामेव दोषाणां ग्रस्तं निरस्तं इत्युक्तौ पश्यन्तु, प्रथमत्र ये ये दोषाः परिगणिताः ते एव तद्भिन्नाः अपि केचन दोषाः सन्ति खलु। निर्हतम् इति दोषः पूर्वत्र आदौ ये दोषाः परिगणिताः तत्र न सन्ति इत्युक्तौ अपर आह इत्युक्तौ अपरस्य पक्षे एतद् भिन्नाः अथवा एतद्रहिताः एतद्दोषरहिताः एतद् भिन्नाः अपि दोषाः सन्ति इति केषाञ्चन मतम् इति भाष्यकारैः उच्यमानम्। इत्युक्तौ पक्षः दर्श्यमानः, केचन एते इमे दोषाः इति प्रतिपादयन्ति, अन्ये केचन इमे दोषाः इति प्रतिपादयन्ति इति। तर्हि प्रथमपक्षे पुनः द्वितीयपक्षे ये दोषाः किं तत्र उभयदोषाः परिगणिताः, तौ समानौ वा? समानं समानम्, उभयमपि समानमेव। तर्हि तत्र प्रथमपक्षे तत्र पुंसि वर्णिताः, अत्र नपुंसि वर्णिताः। एवं तावानेव भेदः, नपुंसिवर्णिताः अपि च निर्हतम् इति दोषः द्वितीये केवलं वर्तते। प्रथमत्र केषाञ्चन आदिमः यः पक्षः वर्तते तेषां पक्षे निर्हत इति दोषः न वर्तते, पश्यन्तु। अपि च द्रुतं विकीर्णम् इत्यादयः इति दोषाः तत्र इतोपि अधिकतया स्वीकृताः तेषां पक्षे, द्वितीयपक्षे। अतः एवं इत्युक्तौ केचन एवं वदन्ति, अन्ये केचन एते दोषाः इति वदन्ति इति। एतैः साकम् अन्येपि सन्ति इति अपरः वदन् अस्ति, तावानेव भेदः। स्पष्टं? इदानीम् अग्रे किम् उच्यते, अपाणिनीयं भवति परन्तु एवं भवितुमर्हति इति भाष्यकारैः उच्यते। अतः पाणिनीयमेव अपेक्षितम् इत्यस्मात् यथा न्यासमेव अस्तु इति सिद्धान्तः उच्यते। यथा न्यासः कृतः अ इ उ ऋ लिक् इति यः पाठः कृतः सः एव भवतु इति। तर्हि अस्मिन् पक्षे दोषः वर्तते खलु, पूर्वं प्रदर्शितः आकृत्युपदेशात् सिद्धमिति चेत् संवृतादीनां प्रतिषेधः वक्तव्यः इति दोषः वर्तते खलु। आकृत्युपदेशात् दोषसहितानां वर्णानामपि प्रतिपत्तिर्भवति यथा न्यासपक्षे। इत्युक्तौ पूर्वं यः पक्षः उक्तः यथा भवतु तथैव इति यः पक्षः उक्तः तस्मिन् पक्षे दोषः वर्तते खलु इति चेत् परिहृतं खलु तत् गर्गादिपाठसामर्थ्यात्। गर्गादिगणे पाठात् ते दोषाः परिहृताः खलु इति चेत् गर्गादिगणपाठस्य प्रयोजनान्तरं वर्तते। अतः इदं प्रयोजनं भवितुं नार्हति, साधुत्वं प्रतिपादयितुं न शक्यते इत्यपि भवद्भिरेव उक्तं खलु इति चेत् इदानीम् उच्यते एकस्य प्रयोजनस्य प्रयोजनद्वयमपि भवितुम् अर्हति। इत्युक्तौ एकस्य न्यासस्य गर्गादिगणपाठस्य प्रयोजनद्वयमपि भवितुम् अर्हति। एकं गर्ग इत्यादीनामेव इति समुदायः एव अपेक्षितः, न गार्ग्यः इत्यपि प्रयोजनं भवितुम् अर्हति। अपि च संवृतादीनामपि निवृत्तिः भवितुम् अर्हति। तेन प्रयोजनद्वयं गर्गादिगणपाठस्य भवितुम् अर्हति इति प्रतिपादयन्ति। ततः श्वः पश्यामः। अवगतम्? तर्हि अत्र समापयामः। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि।
तत्कर्म यन्न बन्धाय सा विद्याया विमुक्तये आयासाया परं कर्म विद्यान्य शिल्प नैपुणम्।